श्री सूर्यकवचम्। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं। स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्त्रातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।